श्रीविजयादुर्गास्तोत्रम्। श्रीगणेशाय नमः। श्रीविजयादुर्गायै नमः। सञ्जय उवाच। धार्तृराष्ट्रं बलं दृष्ट्वा युद्धाय समुपस्थितम्। अर्जुनस्य हितार्थाय कृष्णो वचनमब्रवीत्। श्रीभगवानुवाच। शुचिर्भूत्वा महाबाहो संग्रमाभिमुखे स्थितः। पराजयाय शत्रूणां दुर्गास्तोत्रमुदीरय। सञ्जय उवाच। एवमुक्तोऽर्जुनः सङ्ख्ये वासुदेवेन धीमता। अवतीर्य रथात् पार्थः स्तोत्रमाह कृताञ्जलिः। अर्जुन उवाच। नमस्ते सिद्धसेनानि।